ओम अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। यस्मद्गुरुपरम्परायै नमो नमः। ओम आप्यायन्तु माङ्गानि वाक्प्राणश्चक्षुः श्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोत्। अनिराकरणमस्तु अनिराकरणमेस्तु तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तो शान्तिः शान्तिः शान्तिः। श्रीवेङ्कटेशं करिशैलनाथं श्रीदेवराजं घटिराद्रिसिंहं कृष्णेन साकं यतिराजमीडे स्वप्ने च दृष्टान् मम देशिकेन्द्रान्। यतीश्वरं प्रणम्याहं वेदान्तार्यं महागुरुं करोमि बालबोधार्थं यतीन्द्रमतदीपिकाम्। यतीन्द्रमतदीपिकायां प्रथमो अवतारः पदार्थसमुद्देशः। विशिष्टाद्वैतदर्शने ये पदार्थाः स्वीक्रियन्ते तेषां नामोल्लेखं करोति। यद्यपि पदार्थानां भेदं नैके दार्शनिकाः नैकप्रकारेण कुर्वन्ति, परञ्च विशिष्टाद्वैतिनः येन प्रकारेण पदार्थानां समुद्देशं कुर्वन्ति इति वक्ति। सर्वं पदार्थजातं। ये केचनापि पदार्थाः वर्तन्ते ते समे प्रमाणप्रमेयभेदेन द्विधा भिन्नम्। द्विधा भिन्नम् इत्युक्ते भिन्ना भवन्ति समे पदार्थाः। केन प्रकारेण इति चेत् तदा वक्ति। प्रमाणप्रमेयभेदेन केचन पदार्थाः प्रमाणशब्देन विधीयन्ते। प्रमीयते अनेन इति प्रमाणमित्येव हि प्रमाणशब्दस्य व्युत्पत्तिः। येन द्वारा किमपि तत्त्वं ज्ञायते तदेव साधनं प्रमाणशब्देन विधीयन्ते। प्रमाणविषये दार्शनिकानां मतभेदो वर्तते। चार्वाकाः प्रत्यक्षम् एव प्रमाणम् इति वदन्ति। बौद्धाः प्रत्यक्षम् अनुमानयोः उभयोः प्रमाणमपि स्वीकुर्वन्ति। विशिष्टाद्वैतिनो वयं सांख्याश्च त्रीणि प्रमाणानि इति स्वीकुर्वन्ति। प्रत्यक्ष अनुमान शब्दाश्च। नैयायिकाः उपमानेन साकं चत्वारि प्रमाणानि इति वदन्ति। मीमांसकाः पञ्चप्रमाणानि इति स्वीकुर्वन्ति अर्थापत्या साकम्। अर्थापत्यपि द्विप्रकारवती भवति। श्रुतार्थापत्तिः यथार्थापत्तिश्च इति भेदेन। अद्वैतिनः षट् प्रमाणानि इति वदन्ति। तानि च प्रमाणानि सन्ति प्रत्यक्षानुमानशब्दार्थापत्यनुपलब्धयः। प्रत्यक्षानुमानोपमान शब्द अर्थापत्ति अनुपलब्धिरपि द्विप्रकारवती भवति। योग्यानुपलब्धि सामान्यानुपलब्धि इति भेदेन। योग्यानुपलब्धि इत्युक्ते योग्यस्य अनुपलब्धिः। यद्दर्शनं भवत्येव दर्शनं योग्यं भवति तस्यापि अनुपलब्धिः। अनेनैव प्रकारेण पौराणिकाः अपि अष्टौ प्रमाणानि इति स्वीकुर्वन्ति। तदा वक्ति प्रमाणप्रमेयभेदेन द्विधा भिन्नम्। अत्र स्वमतानुसारेण श्रीनिवासाचार्य वक्ति प्रमाणानि त्रीणैव। अत्र एवकार शब्दः व्यावर्तकः। एव शब्दस्य त्रिप्रकारकाः अर्थाः भवन्ति।
वाक्पदीय ग्रंथे भर्तृहरिभक्ति अयोगः अन्ययोगश्च अत्यंता योग एव च एवकार भिन्नं भिन्नम् एव शब्दस्य त्रिप्रकारकः व्यावर्तक रूपः व्यावर्तक शब्द व्यावर्तक रूपः व्यावर्तक भेदपरः येन प्रकारेण भेदो भवति व्यावर्तक रूपेण प्रकारत्रयेण अर्थं प्रस्तुतम् अयोगः इत्युक्ते संबंधाभाव इत्यर्थः अन्ययोगः अन्यस्य संबंधः अत्यंता योगः अत्यंता उपलब्धि इति त्रयोः इति अर्थाः भवन्ति एवकारस्य अत्र एवकार यः वर्तते सः किं प्रकारकम् इति चेत् यस्मात् कारणात् त्रिणेव इति उक्तं तस्मादेव कारणात् हि यानि कानि च प्रमाणानि दार्शनिकैः स्वीकृतानि सन्ति तेषां समेषां प्रमाणानाम् एतेषु त्रिषु प्रमाणेषु अन्तर्भावो जायते इति अग्रे वक्ष्यते एव। प्रमेयं द्विविधं प्रमाणम् उक्त्वा इदानीं प्रमेयं वक्ति प्रमातुं योग्यं प्रमेयं यत् ज्ञायते प्रमाणेन द्वारा तत् प्रमेय इत्यभिधीयते। यस्य प्रमाणेन द्वारा ज्ञानम् ज्ञायते ज्ञानम् उत्पद्यते ते समे पदार्थाः प्रमेय शब्देन विधीयन्ते। प्रमेयं द्विविधं प्रमेयं द्विप्रकारकं भवति द्रव्याद्रव्यभेदात् द्रव्यञ्च अद्रव्यञ्च। द्रव्यम् इति कथनस्य को अभिप्रायः अवस्थाश्रयत्वं द्रव्यत्वं यस्य पदार्थस्य अवस्था भवति यथा घटो वर्तते घटस्य मृत्पिंडावस्था घटावस्था चूर्णावस्था कपालावस्था इत्यादिकाः अवस्थाः भवन्ति। यथा मनुष्यो वर्तते मनुष्यस्य बाल्यावस्था युवावस्था वृद्धावस्था इत्यादिकाः अवस्थाः भवन्ति। तो येषां पदार्थानाम् अवस्था भवन्ति ते एव पदार्थाः द्रव्यशब्देन विधीयन्ते। येषां पदार्थानाम् अवस्था नै भवन्ति ते एव पदार्थाः अद्रव्यशब्देन विधीयन्ते। द्रव्यञ्च अद्रव्यञ्च द्रव्यं द्विप्रकारकं भवति। द्रव्यशब्दस्य द्रव्यं द्विप्रकारकं भवति जडञ्च अजडं च जडद्रव्यम् अजडद्रव्यम्। जड इति कथनस्य को अभिप्रायः यत् ज्ञानशून्यं वर्तते तद् जडमिति यत् ज्ञानयुक्तं भवति तद् अजडम् इति कथ्यते। ज्ञानशून्यं जडं ज्ञानयुक्तं च अजडम् इति कथ्यते। जडं अजडं च जड़ पदार्थाः द्विप्रकारकाः वर्तन्ते। प्रकृतिः कालश्च प्रकृतिः जड़ा भवति प्रकृतिः अयं स्वभावो भवति सा एव जड़ा सा एव नैकिप्रकारेण भवति प्रवर्तिताः भगवतः सप्तसङ्कल्पेन। सृष्टेः आदौ यदा श्री भगवान् सप्तसङ्कल्पं करोति तदा प्रकृतेः गुणेषु गुणाश्च प्रकृतेः सत्त्वरजस्तमांसि सन्ति तेषु क्षोभम् आयाति किंच तत्र विशृंखलता आयाति। प्रलयावस्थायां तु सर्वे गुणाः समान रूपेण वर्तन्ते। समान अवस्थाकाः समान रूपाः समान मात्राः समान संख्याकाः ते भवन्ति। अतएव तस्मिन् काले जायमाना या सृष्टि भवति सा समासृष्टि इत्यभिधीयते। परञ्च सृष्टिकाले समागते किं भवति यत् विषमा सृष्टि जायते। विषमा सृष्टि जायते इत्युक्ते कश्चन मनुष्यः कश्चन दीनः कश्चन महान् कश्चन धनिकः
इत्यादिकाः गुणाः आयन्ति। वैषम्यम् एव तत्र। तस्यैव श्रीमद्विशिष्टाद्वैतसिद्धान्ते श्रीमल्लोकाचार्यस्वामी प्राहुः मिश्रसत्त्वम् इति। मिश्रसत्त्वशब्देन अभिधानं मकार्षित् श्रीमल्लोकाचार्यस्वामिपादाः। एतद् यः मिश्रसत्त्वं वर्तते तद अंतर्गतम् एव चतुर्दशसंख्याकाः लोकाः वर्तन्ते। एकपाद्विभूति, लीलाविभूति, प्रकृतेः अंतर्गतं ब्रह्मलोकादारभ्य पातालपर्यन्तं ये लोकाः चतुर्दशसंख्याकाः वर्तन्ते ते मिश्रसत्त्वान्तर्गतम् एव वर्तते। मिश्रसत्त्वमिति कथनस्य कोऽभिप्रायः? अयम् अभिप्रायो वर्तते यत् प्रकृतौ सत्वगुणोऽपि वर्तते, रजोगुणोऽपि वर्तते, तमोगुणोऽपि वर्तते। इमे त्रयोः गुणाः सन्ति, परञ्च सत्वगुणोऽपि रजोगुणस्य तमोगुणस्य मिश्रणं वर्तते। रजोगुणोऽपि सत्वगुणस्य तमोगुणस्य मिश्रणं वर्तते। तमोगुणे सत्वरजोः मिश्रणं वर्तते। तदा इयं शंका जायते, यदि सर्वेषु गुणेषु सर्वेषां गुणानां मिश्रणं वर्तते चेत् तदा सत्वगुणः, रजोगुणः, तमोगुणः अभिधानं कस्मात् कारणात् क्रियते, कस्मात् कारणात् भवति? यदि सर्वेषु गुणेषु सर्वेषां गुणानां मिश्रणं वर्तते तदा तस्य उत्तरं वर्तते, यद्यपि सत्वगुणे रजस्तमसोः मिश्रणं तु वर्तते, अथापि सत्वगुणस्य आधिक्यं यस्मात् कारणात् वर्तते तस्मादेव कारणात् सत्वगुण इति। रजोगुणस्य आधिक्यं भवति यस्मात् कारणात् तस्मात् कारणात् तत्त्वरजोगुण इति अभिधानम्। तमोगुणे तमसः एव आधिक्यं भवति। अतएव आधिक्यवशात् एव तेन नाम्ना तेषां गुणानां भवति अभिधानम्। एतादृशी प्रकृति वर्तते। पादोस्य विश्वाभूतानि इति श्रुति प्राह। किंच अपरं जडद्रव्यं किं वर्तते? कालः। काल सत्वशून्यं भवति, तत्र सत्वगुणस्य स्थिति एव नहीं भवति। कालः सः एव अस्मिन् संसारे काल एव नियामकः, काल एव मृत्युशब्देन विधीयते, किन्तु भगवतः लोके कालो हि नियाम्यो भवति। भगवतः इच्छानुसारेणैव कार्यं करोति कालः, न तु भगवान् कालानुसारेण कार्यं करोति। अयमेव भेदः। एतत् सर्वं वैकुण्ठगद्ये श्री भगवान् रामानुजाचार्य प्राह। प्रकृति चतुर्विंशति तत्त्वात्मिका। तत्र प्रकृतेः चतुर्विंशति संख्याकानि तत्त्वानि वर्तन्ते। प्रकृति महतः अहंकारो जायते। महतः अहंकारोऽपि त्रिप्रकारकः। सात्विकः, राजसः, तामसश्च। तत्र सात्विक अहंकारात् इंद्रियाणाम् उत्पत्तिर्भवति। पंचकर्मेन्द्रियाणि, पंचज्ञानेन्द्रियाणि, मनश्च। मनःषष्ठानीन्द्रियाणि इति गीतायां प्राह श्री भगवान्। पंचकर्मेन्द्रियाणि, पंचज्ञानेन्द्रियाणि च जायते उत्पत्तिः। मनसः उत्पत्तिस्तु
सात्विका अहंकार तामसाहंकारयोः संयोगात् जायते इति दार्शनिकानां कथनम्। एतस्मादेव कारणात् अहंकारस्य ये त्रयोः भेदाः भवन्ति तेषां नामानि वर्तन्ते वैकारिका अहंकारः, भूताद्यहंकारः, तैसा अहंकारश्च। वैकारिका अहंकार शब्देन सात्विक अहंकारो विधीयते, तैसा अहंकार शब्देन राजस अहंकारो विधीयते, भूताद्यहंकार शब्देन तामस अहंकारो विधीयते। महर्षि पराशरः विष्णुपुराणे प्राह देवा वैकारिका दश। देव शब्देन अत्र इंद्रियाणि अविधीयन्ते, देवा वैकारिका दश। 10 संख्याकानि ये देवाः वर्तन्ते इत्युक्ते 10 संख्याकानि यानि कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि सन्ति तानि सन्ति वैकारिकानि इत्युक्ते सात्विका अहंकारजन्यानि। भूताद्यहंकार शब्देन पंचमहाभूतानि पंचतन्मात्राणि च अविधीयन्ते। भूतानां या सूक्ष्मावस्था भवति सा एव भूतानाम् अवस्था तन्मात्र शब्देन विधीयन्ते। भूतानां या सूक्ष्मावस्था भवति सा एव भूतानाम् अवस्था तन्मात्र शब्देन विधीयन्ते। पृथिव्याः सूक्ष्मावस्था गन्धतन्मात्र शब्देन, जलस्य सूक्ष्मावस्था रसतन्मात्र शब्देन, तेजसः सूक्ष्मावस्था रूपतन्मात्र शब्देन, वायोः सूक्ष्मावस्था स्पर्शतन्मात्र शब्देन, आकाशस्य सूक्ष्मावस्था श्रुततन्मात्र शब्देन अविधीयते। एतस्मादेव कारणात् श्रुतिरपि अभिधत्ते तस्माद्वाये तस्माद् आकाशो जायते, आकाशात् वायुः, वायेर् आपः, अभ्यः पृथिवी इति श्रुति वर्तते। तदा अहंकारात् इमानि तत्त्वानि जायन्ते, पंचकर्मेन्द्रियाणि, पंचज्ञानेन्द्रियाणि, पंचमहाभूतानि, किंच मनश्च। अनेन प्रकारेण 16 संख्याकाः प्रकृतिभेदाः जायन्ते, प्रकृति 24 तत्त्वात्मिका। तदा अग्रे वक्ति कालस्तुपादिभेदेन त्रिविधः। उपादिभेदेन इत्युक्ते वर्तमान अतीत भविष्यत् भेदेन कालस्य लक्ष्यम् अत्र नैव भवति। कालो हि सत्त्वशून्यो वर्तते, सत्त्वशून्यत्वं कालत्वं, सत्त्वगुणरहितत्वं कालत्वं। सत्त्वगुणरहितत्वे सति परमात्मनियाम्यत्वं, लोकस्य नियामकत्वम्, इमे सर्वाणि लक्षणानि अग्रे वक्ष्यते एव। उपाधिभेदेन त्रिविधः। अग्रे अजडं तो द्विविधम्। जडानां विवेचनं संजातम्, इदानीम् अजडं वक्ति। अजडद्रव्यस्य विवेचनं स्वकरिष्यामि। एतावन्मात्रम् अद्य। जय श्रीमन्नारायण।